ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यं कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम्। अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेन्दोस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषेषु तमासीनमभिवाद्य महामतिं कथामृतरसास्वाद कुशलः शौनको ब्रवीत्। शौनक उवाच अज्ञाध्वान्तविध्वंसकोटिसूर्यसमप्रभः सूताख्या हि कथासारं मम कर्णरसायनम्। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासस्य वैष्णवः क्रियते कथम्। इह घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद्भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं सस्वत् साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगिदुर्लभम्। सूत उवाच प्रीतिः शौनकचित्ते ते यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनम्। भक्त्योघवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रासत्रासनिरनांसहेतवे श्रीमद्भागवतं शास्त्रं कलौ कीरेण भासितम्। परीक्षिते एतस्मात् परं किञ्चिन्मनः शुद्धये न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। सुखं नत्वा वदन् सर्वे स्वकार्यकुशलाः सुरा कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्।
एवं विनिमये जाते सुधाराज्ञा प्रपीयताम् प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व कांचः क्व मणिर्महान् ब्रह्मरातो विचार्यैवं तदा देवाञ्जहासः। अभक्तांस्तांस्य विज्ञाय न ददौ स कथामृतम् श्रीमद्भागवती वार्ता सुरानामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मिता सत्यलोके तुलं बद्ध्वा साधलं सत्यलोके तुलां बद्ध्वा तोलयत् साधनान्यजः। लघून्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं सनकाद्यै पुरा प्रोक्तं नारदाय दयापरे। यद्यपि ब्रह्म सम्बन्धात् श्रुतमेतत् सुरर्षिणा सप्ताह श्रवण विधि कुमारस्तस्य भासितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विधिश्रवे कुतः प्रीतिः संयोगः कुत्र तः सः उवाच। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तयुक्तं कथानकं सुकेन मम यत् प्रोक्तं रहस्यं विचार्य च। एकदा हि विशालायां चत्वार ऋषयो मला सत्संगार्थं समायाता ददृशुस्तत्र नारदम्। कुमारा ऊचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतस्यागमनं तव। इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनाः तवेदं मुक्तसङ्गस्य नोचितं वद कारणम्। नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुवर्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः। न पश्यं कुत्रचिच्छर्म मनः सन्तोषकारकं कलिना धर्ममित्रेण धरेयं वाधिताधुना। सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिनो जीवा वराकाः कूटभाषिणः। मन्दासु मन्दमतयो मन्दभाग्यायुपद्रुता
पाखण्डनिरताः सन्तो विरक्ता सपरिग्रहा तरुणी प्रभुता गेहे स्यालको बुद्धिदायकः कन्या विक्रयिणो लोभात् दम्पतीनां च कल्कनम् आश्रमे यवनैरुद्धास्तीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावानलेनाद्य साधनं भस्मतां गतम् अट्टशूला जनपदा शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह एवं पश्यन् कलेर्दोषान् पर्यटन् अवनीमहं यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वरा एका तु तरुणी तत्र निषन्ना खिन्नमानसा वृद्धौ द्यौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयोः पुरः दश दिक्षु निरीक्षन्ते रक्षितारं निजं वपुः वेज्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूराद् गतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोत्थिता बाला विह्वला चाब्रवीद्वचः बालोवाच भो भो साधु क्षणं तिष्ठ म चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहनं परम् बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच काशी त्वं का विमोचे मा नार्यः का पद्मलोचना वद देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गंगाद्या सरितश्चेमा मत्सेवार्थं समागता तथापि न च मे श्रेयः सेविताया सुरैरपि इदानीं शृणु मद्वार्तां स्वचित्तस्त्वं तपोधन वार्ता मे वितताप्यस्ति मां श्रुत्वा सुखमावह उत्पन्ना द्रविडे साहं वृद्धिं कर्णाटके गता क्वचिन्महाराष्ट्रे गुर्जरे जीर्णतां गतः तत्र घोरकलेर्योगात् पाखण्डे खण्डिताङ्गका दुर्बलाहं चिरं याता पुत्राभ्यां सह मन्दताम् वृन्दावनं पुनः प्राप्य नवीनेव स्वरूपिणी जाताहं युवती सम्यक्
पृष्ठरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतौ मे क्लिश्यतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जडठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुतौ वृद्धा विमोकुतः त्रयाणां सहचारित्वात् वैपरीत्यं कुतः स्थितं घटते जरठा माता तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वद योगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत् तवानघे न विषादस्त्वया कार्यो हरिसन्ते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमुचे मुनीश्वरः नारद उवाच शृणुष्वावहिता वाले युगोऽयं दारुणः कले तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते साठ्य दुष्कर्मकारिणः इह सन्तो विषीदन्ति प्रहृष्यन्ति यसाधवः धत्ते धैर्यं तु यो धीमान् सधीरः पंडितोऽथवा अस्पृश्यान्वलोक्येयं शेषभारकरीधरा वर्षे वर्षे क्रमाज्जाता मङ्गलं चापि दृश्यते न त्वामपि सुतः साकं कोऽपि पश्यति साम्प्रतम् न त्वामपि सुतः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्ध जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नवा धन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रेमौ ग्राहका भावान्न जरामपि मुञ्चतः किंचिद आत्मसुखेनेह प्रसुप्तिर्मन्यते नयो भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो यशुचिः कलिः प्रवृत्ते तौ कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हरिणाप्य धर्म कथमिच्छ्यते इमं मे संशयं छिन्दे त्वद्वाचा सुखितास्म्यहं नारद उवाच यदि पृष्टस्त्वया वाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कश्मलं ते गमिष्यति यदा मुकुन्दो भगवान् मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा दीनवच्छरणं गतः न मया मारणीयोऽयं सारंग इव सारभूः यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभ्यते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुरातः स्थापितवान् कलिजानं सुखाय च
कुकर्माचरणात् सारः सर्वतो निर्गतो धुना पदार्था संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कनलोभेन कथा सारस्ततो गतः अत्युग्रभूरिकर्माणो नास्तिकारौरवा जना तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः काम क्रोध महालोभ तृष्णा व्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपः सारस्ततो गतः मनसश्चाजया लोभात् दम्भात् पाखण्ड संश्रयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं लगतम् पंडितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा अदक्षा मुक्तिसाधने न हि वैष्णवता कुत्र संप्रदाय पुरःसरा एवं प्रलयतां प्राप्तो वस्तुसारः स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परम् जयति जगति मायां यस्य कायाधवस्ते वचन रचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। इति श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये भक्तिनारद समागमो नाम प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु। नमस्कारों। श्रीमन्नारायण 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 नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण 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 नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण